पञ्चमः सर्गः चन्द्रदर्शनम्। ततस्तमध्यं गतम् अंशुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं ददर्श धीमान् दिवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श सीतां सुमताभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्ता तथा प्रदोषेषु च सागरस्ता तथैव तोयेषु च पुष्करस्ता दराजसाचारो निशाकरस्ता हंसो यथा राजतपञ्जरस्तः सिंहो यथा मन्दरकन्दरस्तः वीरो यथा गर्वितकुञ्जरस्तः चन्द्रोऽपि बभ्राज तथाम्बरस्तः स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेत इवोच्चशृङ्गः अस्तीव जाम्बूनदबद्धशृङ्गो रराजचन्द्र परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्कः महाग्रग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्र राज्यं समासाद्य यथा नरेन्द्र तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्ष त्विषिताशदोषः रामाभिरामे रिक्त चित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीस्वना कर्णसुखा प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तं चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रताश्वभद्रासन संकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् स कपिकुलानि परस्परं चाधिकमाक्षिपन्ति भुजांशपीनानधिविक्षिपन्ति मत्तप्रलापानधि विक्षिपन्ति मत्तानि चान्योन्यम् अधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालपन्त्यः तथा परास्तत्र पुनः स्वपन्त्य सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिर्ह्रदो भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धदानान् जगत प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरीयासुधानान् ननन्द दृष्ट्वा च सतान् सुरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स तदानुरूपान् ददर्श कांचिश्च पुनर्विरूपान् ततो वराहाः सुविशुद्धभावाः तेषां श्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुप्रभावा श्रिया ज्वलन्ती स्त्रपयोपगूढा निशीतकाले रमणोपगूढा ददर्श काश्चित् प्रमदोपगूढा यथा विहङ्गा कुसुमोपगूढाः अन्या पुनर्हर्म्य स्थलोपविष्टाः सप्तप्रियाङ्केषु सुखोपविष्टाः वस्तुप्रिया धर्मपरा निविष्टाः ददर्श धीमान् मदनाभिविष्टाः अप्रावृताः काञ्चनराजिवर्णाः काश्चित् पराद्यास्तपनीयवर्णाः पुनश्च काश्चित् लक्ष्मवर्णाः कान्तप्रहीना रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ताः रसमीक्ष्य रामाः गृहेषु हृष्टाः परमाभिरामाः हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमाला वक्राक्षिपक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः ततः ह्रदानामिव
चारुमालाः न त्वेव सीतां परिमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामे क्षणां तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम् उष्णार्दितां सानुसृतास्त्रकण्ठीं पुरावरार्होत्तमं निष्ककण्ठीं सुजातपक्ष्माम् अविरक्तकण्ठीं वने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्ररेखां पां सुप्रदिग्धामिव हेमरेखां शतप्ररूढामिव बाणरेखां वायुप्रभिन्नामिव मेघरेखां सीतामपश्यन् मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इति श्रीमद् रामायणे सुन्दरकाण्डे 5मः सर्गः।